आह्निक कर्माणि ततः षोडश कर्मणां निर्णयः कथ्यते सम्यक् कृष्णाचार्येण धीमता उपलब्धम्। इदानीम् एतावत्पर्यन्तम् आह्निककर्म इति यद्वर्तते तस्य विवरणम् एतावत्पर्यन्तम् अभूत्। इदानीं पूर्वषोडशकर्माणि इति वर्तते, एवम् उत्तरषोडशकर्माणि पूर्वषोडशकर्माणि इति वर्तते। जन्मनः प्रागेव इदं कर्म आरभ्यते। यदा अयं मानवः शिशुरूपेण गर्भं प्रविशति तदारभ्य एव अस्माभिः कर्म प्रारभ्यते। प्रथमं कर्म तदानीमेव आरब्धं भवति। अतः तदनन्तरं विवाहपर्यन्तं षोडशकर्माणि अत्र संक्षेपरूपेण उच्यन्ते। यद्यपि बहवः धर्मशास्त्रीयग्रन्थाः विपुलाः सन्ति, तत्र तस्य व्यत्यासः भवेन्नाम व्यत्यासः इति चेत् कारणद्वयं वर्तते। एकं कारणं भवति सम्प्रदायः इति। परम्परया यश्च विचारः समागतो वर्तते स एव आचारः सम्प्रदायः इत्युच्यते। अतः अस्माकं सम्प्रदायः एवं वर्तते, अस्माकं सम्प्रदायः एवं वर्तते इति सर्वैरुच्यते। अतः सम्प्रदायः एकं कारणं भवति। प्रधानरूपेण अपरं कारणं किम्? तत्र व्यत्यासे कारणं किं भवति इति चेत् देशभेदेन कदाचित् आचारभेदः भवति। यतः भारतदेशे सर्वत्र यत् वातावरणं वर्तते तत् समानं न भवति। क्वचित् प्रदेशे औष्ण्यं, क्वचित् प्रदेशे शीतं भवति। वातावरणे यद्व्यत्यासः वर्तते तदनुगुण्येन अस्माभिः आचारे विभिन्नता समाश्रिता वर्तते। अतः तदनुसृत्य तत्सर्वं परिशील्य प्राक्तनैः आचार्यैः सर्वं निर्णीय एकत्र स्थापितं वर्तते। यद्यपि अस्माभिः विचिन्त्यते, एवं विचिन्त्यते, किं विचिन्त्यते? अस्माभिः एतत् सर्वं पुनः अयं तु योऽयं विषयः अत्र निरूपितो वर्तते, स तु विषयः संशोधनविषयो भवति। अत्र कुतः एवम् उक्तं, तत्र कुतः एवम् उक्तम् इति वयं विमृश्य कथयामः इति वयम् आलोचयामः। परन्तु सहस्राधिकवर्षपर्यन्तं प्राक्तनैः ऋषिभिः, आचार्यैः, महाचार्यैः सर्वं विमृश्य, सर्वं समवलोक्य, सर्वं तत्र प्रयोगविधानेन सर्वं कार्यं कृत्वा अन्ते यश्च निर्णयः सञ्जातः न केवलम् एकस्य समुदायस्य निर्णयः भवति। तादृशसमुदायस्य निर्णयं स्वीकृत्य प्रधानाचार्यरूपेण यः आसीत् सः पुनः स्मृतिग्रन्थं लिखितवान्। अतः इदानीं पुनः अस्माभिः तस्य विमर्शः करणीयं, तत्र किं वर्तते? यद्यपि एतस्य विचारस्य अवकाशः एव नास्ति, यद्यपि इदानीं मया उदाहरणत्वेन एतदुच्यते सर्वदा। इदानीं कोविड् अभूत्। कोविड् काले किं सञ्जातम्? विज्ञानिभिः विमृश्य अस्माभिः एकवर्षपर्यन्तम् अस्य औषधस्य विचारे बह्वी चर्चा कृता वर्तते, पूर्णरूपेण संशोधनं कृतम्। अतः कोविशील्ड् इति वर्तते औषधं, तस्य प्रयोगेन पुनः कोविड् परिहृतो भवति
इति एकवत्सरपर्यन्तम् अस्माभिः सर्वम् आलोचितं बहूनाम् उपरि प्रयोगः कृतः अतः इदम् औषधम् अस्माकं सिद्धमस्ति इति विज्ञाप्य सर्वान् प्रति कोविशील्ड् वा अन्यद्वा सर्वं दत्तवन्तः। इदानीं सर्वैरुच्यते तद्नैव समीचीनं तदसमीचीनम् इति इदानीं सिद्धम्। कुतः एवं सञ्जातम् इति चेत् एकवत्सरपर्यन्तं द्विवत्सरपर्यन्तं यत् संशोधनं तैर्विहितं वर्तते तदनुगुणेन यदौषधं सिद्धं वर्तते तत्र दोषाः सम्भवन्ति। अस्माकं ये ऋषयः आसन् मुनयः आसन् आचार्याः महाचार्याः आसन् ते सर्वं ज्ञातवन्तः। एकसहस्रवर्षपर्यन्तं सर्वं समालोच्य सर्वैः साकं विचार्य च पुनः पुनः इति पुनः पुनः विचारं विधाय सहस्राधिकप्रयोगं कृत्वा सहस्रवर्षपर्यन्तं यदधीतं वर्तते सर्वेषाम् उपरि योऽयं प्रयोगः तैर्विहितः तस्य फलितः अंशः कः इति सर्वमपि स्वीकृत्य अन्ते अयं निर्णयः भवति इति निश्चित्य ग्रन्थे लिखितवन्तः। इदानीं पुनः पुनः प्राचीनैः किं लिखितं कुतः एवं लिखितम् इति पुनः तत्र विमर्शनस्य पुनः अवकाशः यद्यपि नास्ति एव, परन्तु इदानीं किं सञ्जातम् अस्मिन् विज्ञानयुगे पुनः अस्माकं कालः समयः एव नास्ति। प्रधानविचारः अयं समयाभावः, सर्वेषां कृते समयाभावः। अनन्तरं किं सञ्जातं विज्ञानेन सर्वत्रापि नूतन आविष्काराः सम्पादिताः, तदानुगुण्येन नूतनानि वस्तूनि समाजे इदानीं पूर्वम् अस्माभिः किं कृतं तस्य पाकार्थम् अस्माभिः किं चुल्ली स्वीकृत्य चुल्लिका इति वर्तते चुल्ली स्वीकृत्य तत्र इन्धनस्य काष्ठस्य उपयोगं विधाय वयं पाकस्य सिद्धतां कुर्वन्तः आसम् वयं पूर्वम्। इदानीं तस्य आवश्यकता नास्ति, यद्यपि तादृश इन्धनमपि इदानीं नोपलभ्यते, बहु मूल्यं भवति तस्य। अपि च इदानीं ग्यास् इत्यादिकं सर्वम् आगतं वर्तते। अतः एतद् विहाय पुनः प्राचीनकालपर्यन्तस्य धावने अस्माकं तत्र हेतुः नैव दृश्यते, कारणं न दृश्यते, समयस्य व्यर्थता भवति। अपि च तादृशम् आनुकूल्यम् इदानीं नोपलभ्यते। पूर्वं यथा आसीत् तथा इदानीम् आनुकूल्यं नोपलभ्यते तस्मिन् विषये। अतः इदानीं समाजे यत् नूतनतया आविष्कृतं वर्तते तत् स्वीकृत्य एव वयम् उत्तरत्र गच्छामः। परन्तु यत् अस्माकं दृष्टिगोचरं न भवति, इदानीं भगवद्विषये वा धर्माधर्मविषये वा प्रत्यक्षं तत्र प्रमाणं भवितुं नार्हति, अन्यत् स्वीकर्तुं न शक्यते। यतः इदानीमपि विज्ञानिभिः विषये कोऽपि यत्नः नैव समाचरितः। तैः धर्मो नाम अयम् इति तस्य परीक्षारूपेण तत्सर्वं परीक्ष्य तत्सर्वं नैव स्थापितवन्तः। अतः इदानीमपि धर्माधर्मविषये वा अन्यद्विषये वा प्राचीनैः यदुक्तमस्ति स्मृतिग्रन्थे इति विभाव्य अस्माभिः तदनुसरणं कार्यम्। यत्र
बाल्यकालस्य प्राक्तनद्वितीयस्य च यदा सङ्घर्षः भवति तदानीं विचारः करणीयः अस्माभिः तावदेव। अतः प्राक्तनैः यद्यपि देहविषये आरोग्यविषये सम्यगेव आलोचितं वर्तते, तैः किं लिखितं सर्वम् एकत्रीकृत्य कृत्वा तत्र एवं सम्पद्यते इत्येव लिखितं। तत्र प्रयोगरूपेण इदानीं यद् प्रदर्श्यते तथा नैव प्रदर्शितम्। फलितः यो अंशः वर्तते स एव अंशः ग्रन्थेषु निक्षिप्तः। तावदेव। कथं तत् करणीयं, तत्र साधनं किं, कश्च क्रमः तैरनुसृतः, उत्तरत्र स एव क्रमः अस्माभिः अनुस्रियते वा, अनुसर्तुं शक्यते वा न वा, सः क्रमः उत्तरत्र ये आगमिष्यन्ति तेषामपि ज्ञानं भवेद् वा इति नैव तैः विचारः कृतः। अनावश्यकम् इति विभाव्य तैः स तु क्रमः नैव प्रदर्शितः। सर्वं लिखितं, परन्तु मया तदानीम् उच्यते क्लोनिंग सिस्टम्। आधुनिकरूपेण अमेरिकादेशे क्लोनिंग सिस्टम् इति सञ्जातम्। नाम स्वरूप मनुष्याणां प्राणिनां वा सृष्टिः क्लोनिंग सिस्टम् द्वारा भवति। एकरूपमेव भवति, तत्र वर्णव्यत्यासः आकारव्यत्यासः न भवति। 10 जनाः यदि उत्पद्यन्ते, 10 जनाः यदि भवन्ति तर्हि स्वरूपता भवति तेषां। तत्र आकारे वा वर्णे वा अथवा तेषां क्रियादिषु वा कश्चन व्यत्यासः न भवति। क्लोनिंग सिस्टम् द्वारा तत्सर्वं कर्तुं शक्यते इति इदानीं विज्ञानिभिः आविष्कृतं वर्तते अमेरिकादेशे। तत्तेन तत्सर्वं लिखितं मया। परन्तु अस्माकं प्राचीनैः एतत् सर्वं ज्ञातं वा न वा, सर्वं ज्ञातम्। कथम् एतत् करणीयम् इति योऽयं क्रमः वर्तते स तु क्रमः नैव निरूपितः। यतः तेषां पूर्वमेव ज्ञानमासीत्। इदानीम् आवश्यकता, एतस्मिन् समये इदानीम् आवश्यकता वर्तते, अतएव अस्माभिः एतत् स्वीकृत्य क्रियते तावदेव। उत्तरत्र एवं करणीयम् इति तेषाम् इच्छा नासीत्। अतः किं कृतवन्तः, चक्रवर्ती वर्तते, तस्य जन्म कथं सञ्जातं, वेनस्य वेनः आसीत्। स तु दुष्टः राजा, परन्तु दुष्टः राजा। तदानीं स तु मृतः। मृतस्य वेनस्य शरीरं तथैव रक्षितवती तत्पत्नी। एकवत्सरं संजातं, शरीरं नष्टम्। यथा मरणकाले तत्शरीरमासीत् तथैव अभूत्। यदा राज्ये देशे यदा कोलाहलः सञ्जातः, अव्यवस्था सञ्जाता, तदानीं मुनिभिः आलोच्य मृतवेनस्य शरीरं स्वीकृत्य तत्रैव किं कृतवन्तः, तदानीं मथनं कृतवन्तः इति वर्तते। अतः किं जातं, मृतस्य वेनस्य शरीरं स्वीकृत्य भागवते 4th स्कन्धे किं उच्यते, तच्छरीरं स्वीकृत्य ऋषयः मथनं कृतवन्तः। मथनं कृतवन्तः, तदानीं कश्चन विरूपः विकृतः, स एव निषादानाम् अग्रिमः आसीत्। अतः अयं राजा भवितुं नार्हति इति निश्चित्य पुनः वेनस्य भुजप्रदेशः यः वर्तते, तत्प्रदेशे यत् वर्तते तत्र अणवः ये वर्तन्ते तान् अणून् स्वीकृत्य मथनं कृतवन्तः। पृथुचक्रवर्ती समुत्पन्नः, अत्यन्तं दीर्घः, विशालवक्षाः,
ಅತ್ಯಂತಂ ಸುಂದರ ಬೃಹತ್ಕಾಯ ಅಯಂ ಪೃಥುಚಕ್ರವರ್ತಿ ಸಮುತ್ಪನ್ನ ಇತಿ ಭಾಗವತೆ ಉಕ್ತಂ. ಏತತ್ ಕ್ಲೋನಿಂಗ್ ಸಿಸ್ಟಮ್ ಏವ. ಪರಂತು ಮಥನಂ ಕೃತಂ ಇತ್ಯೇತಾವದೇವ ಉಪಲಭ್ಯತೆ ತತ್ರ. ಮಥನಸ್ಯ ಕ್ರಮಃ ಕಃ? ತತ್ರ ಅಣವಃ ಕಿಂ ದೃಶ್ಯಂತೆ ವಾ ನ ದೃಶ್ಯಂತೆ ವಾ? ತೇಷಾಂ ಅಣೂನಾಂ ಸ್ನಾನಃ ಕಥಂ ಕರಣೀಯಃ? ತಸ್ಮಾತ್ ಅನ್ಯಸ್ಯ ಶರೀರಸ್ಯ ಉತ್ಪತ್ತಿಃ ಕಥಂ ಇತ್ಯಾದಿಕಂ ಕಿಮಪಿ ನೋಕ್ತಂ. ಯತಃ ಯತ್ರತ್ರಾಪಿ ಅಸ್ಯ ಅವಶ್ಯಕತಾ ನಾಸ್ತಿ. ಯದಿ ಏವಂ ರೂಪೇಣ ಜನಾಃ ಕುರ್ವಂತಿ ತರ್ಹಿ ದೇಶೆ ಕೋಲಾಹಲಃ ಭವತಿ ಇತಿ ವಿನಿಶ್ಚಿತ್ಯ ತೈಃ ಕಿಂ ಕೃತಂ? ಮಥನಂ ಕೃತಂ ತಾವದೇವ ಉಕ್ತಂ. ತತ್ರ ಕ್ರಮಃ ಕಃ? ಕಥಂ ತಸ್ಯ ಸಂಪಾದನಂ ಇತ್ಯಾದಿಕಂ ಕಿಮಪಿ ನೋಕ್ತಂ. ಋಷೀಣಾಂ ಪುನಃ ಸಮ್ಯಕ್ ಜ್ಞಾನಮಾಸೀತ್. ಪ್ರತ್ಯಕ್ಷಂ ಸರ್ವಂ ದೃಶ್ಯತೆ ತೇಷಾಂ. ಅತಃ ತೈಃ ತಥಾ ಕೃತಂ ಇತ್ಯೇವ ಲಿಖಿತಂ ಅಸ್ತಿ. ಅತಃ ಋಷೀಣಾಂ ಅಜ್ಞಾನಮಿತಿ ನಾಸ್ತ್ಯೇವ ದೇಹ ವಿಷಯೇ ಅರ್ಥಾತ್ ಬ್ರಹ್ಮಾಂಡ ವಿಷಯೇವ. ಅಯಂ ಪಿಂಡಾಂಡಃ ಅಸ್ಮಾಕಂ ಸರ್ವತಃ ಬಹಿಃ ಯದ್ವರ್ತತೆ ಸತು ಬ್ರಹ್ಮಾಂಡಃ. एवञ्च ब्रह्माण्डस्य विषये पिण्डाण्डस्य विषये, पिण्डाण्डः नाम शरीरम्, एतस्य विषये वा अथवा बाह्यलोकानां विषये वा तेषां समीचीनं ज्ञानम् आसीदेव, परन्तु सर्वं सुस्पष्टतया नैव निरूपितवन्तः। कुतः? अनावश्यकम् इति विभाव्य उत्तरत्र एतत् सर्वं स्वीकृत्य दुष्कृत्यं क्रियते इति भावनया च तैः किमपि विस्तृतरूपेण नैव लिखितमस्ति। अतः स्मृतिकाराणां यद्वचनं वर्तते तदत्यन्तं समीचीनं भवति। पुनः पुनः तत्र एवं कुतः उक्तं तथा कुतः उक्तं एवं पुनः विचारयामः, विमर्शनं कुर्मः इत्यस्य अवकाशः एव यद्यपि नास्ति। इदानीं कालः, इदानीं विज्ञानकालः समुत्पन्नः, अतः योऽयं क्रमः अस्माकम् अनुकूलो भवति, इदानीं सुलभो भवति, स तु क्रमः अस्माभिः आश्रियते तावदेव। अतः षोडशकर्मविचारेऽपि पूर्वमेव ज्ञात्वा तैः लिखितं वर्तते। तदेव उक्तं निरूप्य आह्निककर्माणि ततः षोडशकर्मणां निर्णयः कथ्यते सम्यक् कृष्णाचार्येण धीमत। अहमस्मि कृष्णाचार्यः, राघवेन्द्रस्वामिनां शिष्यः। अहं यद्यपि तैः सम्प्राप्तविद्यः अहम्, अतएव अहमपि धीमान्। अतः धीमता मया कृष्णाचार्येण इदानीं सम्यक् निर्णयः एव कथ्यते मया। अतः पुनः पुनः निर्णयार्थं विवादस्य आवश्यकता नास्ति इति तेषां प्रतिज्ञा। इदानीम् उच्यते संस्कारपरिभाषा च सूच्यते लेशतोऽधुना। संस्कारस्य इदानीं परिभाषा इति यद्वर्तते, अर्थात् षोडशसंस्काराणां नामानि इति यद्वदन्ति, नामधेयम् इत्यदि वदन्ति, तदहं प्रथमतः उल्लिखामि इति कृत्वा लेशतः अधुना सूच्यते। किं? गर्भाधानं प्रथमसंस्कारः, गर्भाधानं, पुंसवनं, सीमन्तः, जातकर्म, नामकर्म अर्थात् नामकरणम्, अन्नप्राशनम्, अनन्तरं चौलः, अनन्तरम् उपनयनं, चौलम् अथवा चौलः, चौलम्, उपनयनं, प्राजापत्यम्, अनन्तरम् आग्नेयव्रतम्, अनन्तरं वैश्वदेवव्रतम्, सौम्यव्रतम्, स्नातकव्रतम्, अनन्तरं विवाहः, अनन्तरं देवयज्ञः,
ಪಿತೃಯಜ್ಞಃ, ಭೂತಯಜ್ಞಃ, ಮನುಷ್ಯಯಜ್ಞಃ, ಬ್ರಹ್ಮಯಜ್ಞಃ ಇತಿ ಪಂಚಯಜ್ಞಾಶ್ಚ ಅತ್ರ ನಿರೂಪಿತಾಃ. ಪುನಃ ಷೋಡಶ ಕರ್ಮಣಾಂ ಅತ್ರ ನಾಮಾನ್ಯಪಿ ಉಲ್ಲಿಖಿತಾನಿ ವರ್ತಂತೆ. ಗರ್ಭಾದಾನಂ ಪುಂಸವನಂ ಸೀಮಂತೋ ಜಾತಕರ್ಮ ಚ ನಾಮಕರ್ಮಾನ್ನ ಪ್ರಾಶನೆ ಚ ಚೌಲೋಪನಯನೆ ತಥಾ ಪ್ರಾಜಾಪತ್ಯಂ ತದಾಗ್ನೇಯಂ ವೈಶ್ವದೇವಂ ಚ ಸೌಮ್ಯಕಂ ಸ್ನಾತಕಂ ಚ ವಿವಾಹಶ್ಚ ಏತಾವತ್ಪರ್ಯಂತಂ. ಅನಂತರಂ ಯಜ್ಞೋ ದೈವಶ್ಚ ಪೈತೃಕಃ ಭೌತಿಕಃ ಮಾನುಷಃ ಬ್ರಹ್ಮಃ ಇತಿ ಪಂಚ ಯಥಾಕ್ರಮಂ. ತತ್ರ ತತ್ರ ಪುರಾಣೇಷ್ವಪಿ ಏತದುಚ್ಯತೆ ಪಂಚಯಜ್ಞಪರೋ ನಿತ್ಯಂ ಇತಿ. ಕಶ್ಚಿತ್ ಬ್ರಾಹ್ಮಣಃ ಆಸೀತ್, ಸಹ ಪಂಚಯಜ್ಞಪರಃ. ದೇವಯಜ್ಞಃ, ಋಷಿಯಜ್ಞಃ, ಪಿತೃಯಜ್ಞಃ, ಅನಂತರಂ ಮಾನವಯಜ್ಞಃ, ಭೂತಯಜ್ಞಃ ಇತಿ ಪಂಚಯಜ್ಞಾಃ ಗ್ರಂಥೇಷು ನಿರೂಪಿತಾಃ. ಅತಃ ಇದಾनीमेव अन्यैः क्रिश्चियन् जनैः एव एतदुच्यते इति विचारयन्ति बहवः. किं प्राणिनाम् उपरि अनुकम्पः करणीयः, दया प्रदर्शनीया. एतत् प्राक्तनकाले अस्माकं ऋषिभिः एतत् सर्वम् उक्तम्. तदेव वर्तते मानुषयज्ञम् इति वर्तते, भूतयज्ञः इत्यपि वर्तते. भूतयज्ञो प्रथमतः देवयज्ञः, अनन्तरं ऋषियज्ञः, अनन्तरं पितृयज्ञः, मानवयज्ञः, अनन्तरं भूतयज्ञः इति पञ्चयज्ञाः वर्तन्ते इति उक्तम्. अन्तिमः यज्ञः कः? भूतयज्ञः. भूतयज्ञो नाम कः इति चेत् भूतयज्ञो नाम प्राणिनां कृते प्रतिदिनम् आहारादिकम् अस्माभिः दातव्यम्. तदर्थं किञ्चित् निक्षेपणीयं भवति. तदेव शास्त्रेषु उक्तं बलिहरणम् इति. अतः प्रतिदिनं गोग्रासः इति दृष्ट्या गां प्रत्यपि अस्माभिः किञ्चित् दातव्यम्. अनन्तरम् अन्येषां प्राणिनां पक्षिणां कृते किञ्चित् उच्छिष्टं यद्वर्तते तदपि निक्षेपणीयं बहिः. बलिहरणं करणीयम्. इत्येतत् सर्वं भूतयज्ञस्य प्रसङ्गे सर्वम् उक्तं वर्तते. अतः यथा अस्माकं जगति जीवितुम् अवकाशो वर्तते, अधिकारो वर्तते, तद्वदेव प्राणिनामपि अधिकारो वर्तते. प्राणिनां जीवनक्रमः अन्यः, अस्माकं जीवनक्रमः अन्यः. अस्माकं यदि भूतयज्ञः इति यद् वर्तते तद्विषये अस्माकं प्राचीनैः एवम् आलोचितमस्ति. भूतयज्ञो नाम प्राणिनां कृते अस्माभिः प्रतिदिनं बलिहरणादिकं करणीयम्. प्राणिनां कृते अस्माभिः किञ्चित् दातव्यं भवति. तत्रापि विशेषरूपेण यदुल्लिखितं वर्तते गोग्रासः इति. गोग्रासः प्रतिदिनम् अस्माभिः समर्पणीयः इति. यतः गोसकाशादेव अस्माकं सर्वं समुपलभ्यते. तदुपरि अस्माभिः यज्ञादिकर्माणि क्रियन्ते. अतः इति उच्यते एव तत्सर्वम्. अतः प्रत्येकरूपेण गोग्रासः प्रतिदिनं समर्पणीयः गोग्रासः इति तद्विशिष्य उल्लिख्य अनन्तरं बलिहरणम् इति वर्तते. भूतयज्ञो नाम अयमेव. बलिहरणं नाम अस्माभिः यद् पक्तं वर्तते तदु भोजनात् पूर्वमेव किञ्चिदन्नं स्वीकृत्य बहिः निक्षेपणीयं प्राणिनां पक्षिणां कृते. अनन्तरं यद् भुज्यते
ಭೋಜನಾನಂತರಂ ಸೇವಕಾನಾಂ ಕೃತೆಪಿ ಭೋಜನಂ ದೇಯಂ ಇತಿ ವರ್ತತೆ. ಅಸ್ಮಾಕಂ ಯೋಯಂ ಪರಿವಾರೋ ವರ್ತತೆ ಸರ್ವೇಷಾಂ ಪರಿವಾರಸ್ಥಾನಾಂ ಜನಾನಾಂ ಕೃತೆ ಭೋಜನಂ ದೇಯಂ ಇತಿ ವರ್ತತೆ. ಅನಂತರಂ ಗೃಹೇ ಯೇ ಪ್ರಾಣಿನಃ ಸಂತಿ ಜಂತವಃ ಸಂತಿ ತೇಷಾಂ ಕೃತೆಪಿ ಆಹಾರಃ ದೇಯಃ. ಅಯಮೇವ ಶಾಸ್ತ್ರೇಷು ಭೂತಯಜ್ಞಃ ಇತಿ ಉಕ್ತಮಸ್ತಿ. ಅತಃ ಪ್ರಾಣಿನಾಂ ಉಪರಿ ದಯಾ ಪ್ರದರ್ಶನೀಯ ಇತಿ ಅನ್ಯೈಃ ವಕ್ತವ್ಯಂ ಇತಿ ನಾಸ್ತಿ. ಅಸ್ಮಾಕಂ ಪ್ರಾಚೀನೈಃ ಏತತ್ ಸರ್ವಂ ಆಲೋಚ್ಯ ಲಿಖಿತಂ ವರ್ತತೆ. ಮಾನವಯಜ್ಞೋ ನಾಮ ಮಾನವಸ್ಯ ಹನನಂ ಇತಿ ನಾರ್ಥಃ. ಮಾನವಯಜ್ಞೋ ನಾಮ ಮತ್ಸಮೀಪೆ ಧನಂ ವರ್ತತೆ. ಯಥಾ ಕದಂಚಿತ್ ಅಹಂ ಸುಖೇನ ಜೀವಾಮಿ. ಯಥಾ ಅಹಂ ಜೀವಾಮಿ ತದ್ವದೇವ ಅನ್ಯೇಷಾಂ ಮನುಜಾನಾಂ ಅಪಿ ಜೀವಿತುಂ ಅಧಿಕಾರಃ ಅವಕಾಶೋ ಲೋಕೆ ಭಗವತಾ ಕಲ್ಪಿತೋ ವರ್ತತೆ. ತೇಷಾಮಪಿ ಯಥಾ ಅಂಗಾನಿ ಅಸ್ಮಾಕಂ ದೇಹೆ ದೃಶ್ಯಂತೆ ತಥಾ ತೇಷಾಮಪಿ ಅಂಗಾನಿ ವರ್ತಂತೆ. ಅತಃ ನ ಕೇವಲಂ ಅಸ್ಮಾಕಂ ಏವ ಜೀವನಂ ಭೂಲೋಕೆ ಭವೇತ್. ಯೇ ದೀನಾಃ ವರ್ತಂತೆ, ಯೇ ವೃದ್ಧಾಃ ವರ್ತಂತೆ, ರೋಗಿಣಃ ವರ್ತಂತೆ, ನಿರ್ಧನಾಃ ವರ್ತಂತೆ, ತೇಷಾಂ ಕೃತೆಪಿ ಅಸ್ಮಾಭಿಃ ಕಿಂಚಿತ್ ದೇಯಂ ಭವತಿ. ಅತಃ ಅತಿಥಿ ಸತ್ಕಾರಃ ಇತಿ ಶಬ್ದೇನ ತತ್ಸರ್ವಂ ಸಂಯುಜ್ಯ ಏಕತ್ರ ಉಕ್ತಂ ತದೇವ ಪುನಃ ಸ್ಮೃತಿಗ್ರಂಥೇಷು ಮಾನವಯಜ್ಞಃ ಇತಿ ಉಚ್ಯತೆ. ಅತಃ ಉತ್ತರತ್ರ ಉಚ್ಯತೆ ಅತ್ರೈವ ಕಥಂ ಕರಣೀಯಂ ಮಾನವಯಜ್ಞಃ ಇತಿ. ಪ್ರತಿದಿನಂ ದೇವಪೂಜಾನಂತರಂ ನೈವೇದ್ಯಸ್ಯ ಭೋಗಸ್ಯ ಭಗವತಃ ಭೋಗಸ್ಯ ಸಮರ್ಪಣ ಅನಂತರಂ ಬಹಿರಾಗತ್ಯ ಯಃ ಕೋಪಿ ಅತಿಥಿಃ ಅಸ್ಮಾಕಂ ಗೃಹಂ ಪ್ರತಿ ಭೋಜನಾರ್ಥಂ ಆಗಚ್ಚತಿ ವಾ ಇತಿ ತತ್ರ ಕಿಂಚಿತ್ ಕಾಲಂ ಸ್ಥಿತ್ವಾ ನಿರೀಕ್ಷಣಂ ವಿಧಾಯ ಅನಂತರಂ ಅಂತರಾಗತ್ಯ ಭೋಜನಂ ಸ್ವೀಕರಣೀಯಂ ಇತಿ ನಿಯಮೋ ವರ್ತತೆ. ಅತಃ ಅಯಮೇವ ಅತಿಥಿ ಸತ್ಕಾರಃ. ಇದಾನಿಂ ಕಿಂಚಿತ್ ಕಷ್ಟಂ ಭವತಿ ತತ್ ಭವತು ನಾಮ ಪರಂತು ಯೈಃ ಅನ್ನಾದಿಕಂ ಪ್ರಾರ್ಥ್ಯತೆ ತೇಷಾಂ ಕೃತೆ ಕಿಂಚಿತ್ ದೇಯಂ. ಯಥಾ ಅಸ್ಮಾಕಂ ಜೀವನಾರ್ಥಂ ಅಧಿಕಾರೋ ವರ್ತತೆ ತದ್ವದೇವ ಸಮೇಷಾಂ ಮನುಷ್ಯಾಣಾಂ ಮನುಜಾನಾಂ ಅಧಿಕಾರೋ ವರ್ತತೆ ಇತಿ ದೃಷ್ಟ್ಯಾ ಅಸ್ಮಾಭಿಃ ಯತ್ ಸಂಪಾದಿತಂ ಧನಂ ವರ್ತತೆ ತಸ್ಮಿನ್ ಧನೆ ಕಶ್ಚನ ಭಾಗಃ ತೇಷಾಂ ಕೃತೆ ದೇಯಃ. ತದ್ದನಮಪಿ ದೇಯಂ ಭವತಿ ಆಹಾರೋಪಿ ದೇಯಃ. ಏವಂ ವ್ಯವಸ್ಥಾ ಶಾಸ್ತ್ರೇಷು ಸ್ಮೃತಿಗ್ರಂಥೇಷು ವರ್ತತೆ. ತದೇವ ಮಾನವಯಜ್ಞಃ ಇತಿ ಉಕ್ತಂ. ಅತಃ ಏತತ್ ಸರ್ವಂ ಪ್ರಾಕ್ತನೈಃ ಸರ್ವಂ ಸಮಾಲೋಚಿತಂ. ತದರ್ಥಂ ಇದಾನಿಂ ಸಂಸ್ಕಾರ ಪರಿಭಾಷಾ ಇತಿ ದೃಷ್ಟ್ಯಾ ಪ್ರಥಮತಃ ಗರ್ಭಾಧಾನಂ ಪುಂಸವನಂ ಸೀಮಂತಃ ಜಾತಕರ್ಮ ಇತ್ಯಾದಿ ಕ್ರಮೇಣ ಷೋಡಶ ಕರ್ಮಾಣಿ ನಿರೂಪಿತವಂತಃ. ಪಂಚಯಜ್ಞಾಶ್ಚ ನಿರೂಪಿತಾಃ ಸಂತಿ ಇತಿ ಆರಂಭೆ ಏತತ್ ಉಕ್ತಂ. ಇದಾನಿಂ ಅನಂತರಂ ಕಿಂ ಕ್ರಿಯತೆ? ಅಸ್ಯೈವ ಸಂಸ್ಕಾರ ಪರಿಭಾಷಾಯಾಃ ವಿವರಣಂ ಕ್ರಿಯತೆ. ಇದಾನಿಂ ಅನಂತರಂ ತದುಚ್ಯತೆ. ತತ್ರಾಪಿ ವಿಶೇಷರೂಪೇಣ ಬಹು ಭವತಿ. ತತ್ಸರ್ವಮಪಿ ಅನ್ಯೇಷಾಂ ನ ಜ್ಞಾಯತೆ. ಅತಃ ತತ್ಸರ್ವಂ ಅತ್ರ ಏಕತ್ರ ಲೇಖನೀಯಂ. येन केनापि एतत् सर्वं पठ्यते इति दृष्ट्या पठित्वा अस्य अनुसरणं क्रियते इति दृष्ट्या एकत्र स्थापितं वर्तते. अनन्तरम् उच्यते अष्टक स्थालीपाकः. एवमुच्यते सप्तैते पाकयज्ञाख्या हविर्यज्ञस्तथा परे अज्ञाधेयं चाग्निहोत्रं निरूढपशुबन्धनम् इष्टिराग्रयणी दर्श पौर्णमासौ तथैव च सौत्रामणी चेति सप्त तथाग्निष्टोम एव च अत्यग्निष्टोम उक्त्यश्च षोडशी वाजपेयकः आप्तोर्यामा अतिरात्रञ्च सप्त संख्याः क्रमस्मृताः इति
एतदपि उक्तं वर्तते। यद्यपि एतद् अन्यत्र न ज्ञायते परन्तु अत्रैव उक्तं। मूलं यद् एतद् वर्तते अष्टका च तथा स्थाली पाकश्राद्धं च वार्षिकम् श्रावण्यग्रहिणी चैत्री तथैव आश्वयुजी तथा इति एतदुक्तम्। अर्थात् अत्र अष्टका स्थालीपाकः वार्षिकश्राद्ध श्रावणी अग्रहणी चैत्री आश्वयुजी इति अष्टकादारभ्य आश्वयुजी इति एतावत्पर्यन्तम् सप्तपाकसंस्थाः वर्तन्ते इति उच्यते। अनन्तरम् अज्ञादेयः अग्निहोत्रम् विदूरपशुबन्धः इष्टिः आग्रहिणी दर्शपूर्णमासौ सौत्रामणि इति अज्ञादेयादारभ्य सौत्रामणि पर्यन्तम् सप्त हविर्यज्ञाः निरूपिताः सन्ति। अनन्तरं पुनः अग्निष्टोमः अत्यग्निष्टोमः उक्त्यः षोडशी वाजपेयी आप्तोर्याम अतिरात्रम् इति सप्त धर्माश्च निरूपिताः सन्ति। एवं यद्यपि संस्काराः षोडश संस्काराः इति अस्माभिरुच्यते परन्तु यद्यपि आहत्य 40 संस्काराः सन्ति इति वदन्ति। आहत्य एतत् यतः प्रधानतया यदुक्तमस्ति षोडश संस्काराः इति विवाहपर्यन्तं तावदेव अस्माभिरुच्यते परन्तु यद्यपि मनुष्याणां कृते कियद्वर्तते 40 मुनिसम्मताः संस्काराः सन्ति इति। आचार्य एकः प्रश्नः अस्ति। अत्र संस्कारपरिभाषा इति उक्त्या नामधेयमेव स्वीकृतं वा? इत्युक्ते परिभाषा इत्युक्ते किमपि तस्य अर्थमपि वदन्ति वा केवलं नामधेयमेव परिभाषारूपेण वर्तते? नामधेयमेव परिभाषा इति। यथा व्याकरणशास्त्रे संज्ञाप्रकरणं परिभाषाप्रकरणम् इति वर्तते। तत्र परिभाषाप्रकरणं नाम किम्? इत् भवति। इति परिभाषा। तद्वदेव एतत् परिभाषा उच्यते इदानीम्। अनन्तरं तस्य विवरणं किम् इत्यपि उत्तरत्र निरूप्यते। अर्थात् किम्? नामधेयम् इत्येव अर्थः तस्य। परन्तु रूढनामधेयम् इति नार्थः। किञ्चिदर्थं स्वीकृत्य नाम दत्तमस्ति। इदानीं गर्भाधानम् इति वर्तते। केवलं नामधेयम् इति न। गर्भाधानं नाम किम्? कदा करणीयम्? कस्य करणीयम्? एतत् सर्वम् उच्यते। अतः गर्भाधानं परिभाषा भवति। केवलम् इति संज्ञा वर्तते। इति परिभाषा इत्युच्यते। कदा इत् कदा भवति? इत् इत्यस्य अर्थः कः? हलन्त्यम् उपदेशे अन्त्यं हल् इत् स्यात् इति उच्यते। तथा परिभाषा शब्दस्य प्रयोगः कृतः। न केवलं संज्ञा इति। रामः कृष्णः इति यथा संज्ञा भवति तथा न इत्येव अर्थः।